ദേവി മഹാത്മ്യം അർഗളസ്തോത്രം. അസ്യ ശ്രീ അർഗളസ്തോത്രമന്ത്രസ്യ വിഷ്ണു ഋഷിഃ അനുഷ്ടുപ് ഛന്ദഃ ശ്രീ മഹാലക്ഷ്മീർദേവതാ മന്ത്രോദിതാ ദേവ്യോ ബീജം നവാർണോ മന്ത്രശക്തിഃ ശ്രീ സപ്തശതി മന്ത്രസ്തത്വം ശ്രീ ജഗദംബാ പ്രീത്യർത്ഥേ സപ്തശതി പടാഗത്വേന ജപേ വിനിയോഗഃ. ധ്യാനം. ഓം ബന്ദൂകകുസുമാഭാസം പഞ്ചമുണ്ടാദിവാസിനീം സ്ഫുരച്ഛന്ദ്രകലാരത്ന മകുടാം മുണ്ടമാലിനീം ത്രിനേത്രാം രക്തവസനാം പീനോനദഖടസ്തനീം പുസ്തകം चाक्षमालां च वरं चाभयगं क्रमात् ददतीं संस्मरे नित्यम् उत्तरां नायनामिदाम्। अथवा या चण्डी मधुकैडदाभि दैत्यदलिनी या महाशोन्मुलिनी या धूम्रक्षणचण्डमुण्डमदनी या रक्तबीजाशनी शक्तिशुम्भ दैत्यदलिनी या सिद्धिदात्री परा सा देवी नवकोटिमूर्ति सहिता मां पातु विश्वेश्वरी। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ जयित्वां देवि चामुण्डे जय भूतापहारिणि जय सर्वगदे देवी कालरात्रि नमोऽस्तु ते। मधुकैडभ विद्रादि विधातृ वरदे नमः। ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमाधात्री स्वाहा स्वधा नमोऽस्तु ते। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि धूम्रनेत्रवधे देवी धर्मकामार्थदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि निशुम्भ शुम्भ निर्नाशि त्रैलोक्यशुभदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि वदि वन्दितिं तं क्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्य सर्वदा भक्त्या चापर्णे दुरिदापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देवी दिशो जहि चण्डिके सततं युद्धे जयन्ती पापनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवी परं सुखं। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवि कल्याणं विदेहि विपुलां श्रियं। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विषदां नाशं विदेहि बलमुच्चगैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरो रत्न निकृष्टक्षरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्त्वन्तं लक्ष्मीवदं मां कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्पनिषूदिनि। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शाश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुधानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणी पतिस्तम्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनो धाम दत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि द्विषो देहि भार्या मनोरमां देहि मनोवृत्तानुसारिणीं। रूपं देहि जयं देहि यशो देहि द्विषो जहि तारुणीं दुर्गसंसार सागरस्याचलोद्भवे। रूपं देहि जयं देहि यशो देहि द्विषो जहि। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः। सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम्। इति श्री अर्गलास्तोत्रं समाप्तम्। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। Thank you.